सुप्रभातं शिष्यवरः। अद्य वयम् ई कंटेंट मध्ये सप्तम्यां कक्षायां संस्कृत विषये सूक्तयः इति पाठं पठिष्यामः। सूक्तयः अस्यः सन्धिविच्छेदः सु उक्तयः। सु इति सुन्दरं शोभनं श्रेष्ठं वा। उक्तयः इति कथनानि वचनानि वाक्यानि वा। अर्थात अस्मत् कृते यस्मिन् वाक्ये किञ्चित् श्रेष्ठं भवेत् सः सूक्तिः इति वयं वक्तुं शक्नुमः। तदा अस्माकं प्रथमं पाठस्य सूक्तयः अनेकानि सूक्तयः प्रदत्तानि सन्ति। तदा अहम् आदर्शवाचनं करोमि। भवान् पश्यतु, आदर्शवाचनेन सह भवान् अपि पश्यतु। सत्यं वद, अर्थात सर्वदा सत्यं वदितव्यम्। धर्मं चर, धर्मस्य आचरणं कर्तव्यः इति। मातृदेवो भव, पितृदेवो भव। मातृदेवो भव अर्थात मातृ ही देवतावत् मन्येत। मातरं देवतावत् आचरणं भवेत्। पितृदेवो भव अर्थात पितरमपि ही अस्माभिः कृते देवताः इति मन्येत। आचार्य देवो भव, आचार्य इति गुरुः, सः अपि देवः इति ही अस्माभिः ज्ञातव्यः। अतिथि देवो भव, अतिथिः अपि अस्माकं कृते देववत्। स्वाध्यायः परमं तपः अर्थात विद्यार्थिनां कृते अन्य तपस्या आवश्यकताम् एव नास्ति। तस्य कृते स्वपुस्तकानां स्वाध्याय एव महान् तपः। परोपकारार्थम् इदं शरीरम् अर्थात अस्माकं शरीरं परोपकारार्थम् एव अस्ति। विद्वान् सर्वत्र पूज्यते अर्थात विद्वज्जनस्य सर्वत्र आदरं भवति। विद्याविहीनः पशुः अर्थात यस्य पार्श्वे विद्या नास्ति। साहित्ये पशुवत् इति मन्यते। कीर्तिर्यस्य स जीवति अर्थात अस्मिन् संसारे यस्य कीर्ति अस्ति सः जीवन समीचीनतया जीवति। कीर्ति ही नास्ति स मृतवत् इति अस्य सूक्तयः अर्थः। सत्यमेव जयते नानृतम् अर्थात सत्य सर्वदा विजयं भवति। सत्यस्य सर्वदा विजयं भवति। नानृतम् अर्थात मिथ्या झूठ। अनृतं विजयं नास्ति अर्थात सत्यमेव जयते। सत्य की ही जीत होती है, झूठ की नहीं। भिन्न रुचिर ही लोकः अस्मिन् संसारे सर्वेषां जनानां भिन्न भिन्नाः रुचिः भवन्ति इति। भिन्न रुचिः लोकः। शीलं परम भूषणम अर्थात शीलता
मानवस्य महान् आभूषणम् अस्ति। यादृशी भावना यस्य सिद्धिर्भवति तादृशी, अर्थात यस्य यादृशी भावना भवति तादृशेव तस्य फलं प्राप्नोति इति भावः। अहिंसा परमो धर्मः, अर्थात अहिंसा हिंसा यस्मिन् न भवेत् स अहिंसा सेव महान् धर्मः अस्ति। असतो मा सद्गमयः, अर्थात असत्यं प्रति मां गमयः, सर्वदा सत्यं प्रति गन्तव्यम् अस्माभिः। तमसो मा ज्योतिर्गमयः, तमसः इति अंधकारः, अंधकारं प्रति मां गच्छेत्। ज्योतिः इति प्रकाशं ज्ञानं प्रति गन्तव्यः इति अर्थः। मृत्योर्मा अमृतं गमयः, मृत्युं प्रति मां गच्छेत्, अमृतं प्रति गच्छेत् इति भावः। विद्या ददाति विनयम्, अर्थात विद्या सर्वदा विनयं ददाति। वृक्षाणां कर्तनं पापम्, अर्थात वृक्षाणां कर्तनं पापं यानी हिंसा भवति इति कृत्वा कदापि वृक्षाणां कर्तनं न भवेत्। वसुधैव कुटुम्बकम्, अर्थात वसुधा इति पृथ्वी, कुटुम्बकं परिवारः, अर्थात संपूर्णमेव पृथ्वी ही परिवारः इति महान् जनानां विचारः। विद्याधनं सर्वधनं प्रधानम्, अर्थात सर्वेषु धनेषु विद्याधन प्रधानः। विद्याधन समान कोऽपि धनम् एव नास्ति अस्मिन् संसारे इति कृत्वा विद्याधनं सर्वधनं प्रधानम्। ज्ञानं भारः क्रियां विना, अर्थात बिना क्रिया के ज्ञान भार के समान होता है। अर्थात यदा अस्माकं कोऽपि ज्ञानं वर्तते तस्य ज्ञानस्य अन्यत् देयं भवति। तत् ज्ञानम् अवश्यमेव किंचित् द्वितीयं देयं भवति, परञ्च यः कोऽपि ज्ञानस्य प्रयोगम् एव न करोति तदा तत्कृते ज्ञानः भारवत् भवति इति अस्य सूक्तिः भावः। श्रद्धावान् लभते ज्ञानं, यस्मिन् हृदये श्रद्धा भवति सः ज्ञानम् अवश्यमेव प्राप्नोति इति भावः। शरीरं माध्यम खलु धर्म साधनम्, अर्थात अस्माकं शरीरः एव धर्मस्य साधनम् अस्ति। संतोषः परमं सुखम्, अर्थात अस्मिन् संसारे येन संतोषं प्राप्तवन्तः सः परमं सुखी इति भावः। अति सर्वत्र वर्जेत, यानी अति सर्वत्र वर्जेत, कुत्रापि अति न भवेत्। कार्यं कर्तव्यं, भोजनं कर्तव्यं, भाषणं कर्तव्यं, परञ्च अति ही कदापि न भवेत्। यदा अति भवति शास्त्रे वर्जितम् अस्ति इति लिखितम् अस्ति, अति सर्वत्र वर्जेत। अति इति दुष्करं कार्यमपि भवितुं शक्यते, संकेतः वर्तते इति कृत्वा अति सर्वत्र वर्जेत। हितं मनोहारी च दुर्लभम वचः, अर्थात कोऽपि वचनम् अस्माभिः कृते हितकारमपि भवेत् तथा
मधुरमपि भवेत् इति कदापि न भवितुं शक्यते। हितकारकः वचनः किंचित कटु अपि भवति। यदा अस्माकम् उदरे पीडा जायते तत्कर्ते यः औषधिं स्वीकुर्मः स कटु भवति, परञ्च औषधि सेवनेन शीघ्रतया उदरस्य पीडा नष्टं भवति इति कृत्वा हितं मनोहारी च दुर्लभं वचः हितकारकः तथा च मनहारी मनस्य कर्ते शुभं भवेत्। एतादृशं दुर्लभं भवति। एतादृशः वचनः मानवस्य कर्ते दुर्लभं भवति। यः हितकारकमपि भवेत् मनोहारी अपि भवेत्। माता भूमि पुत्रोऽहं पृथिव्याः। भूमि अस्माकं मातृवत् तथा च अहं व वयं वा सर्वे पृथिव्याः पुत्रवत् इति कृत्वा माता भूमि पुत्रोऽहं पृथिव्या। संसर्गजा दोषगुणा भवन्ति। संसर्गजा इति संगत्याः दोषगुणाः आगच्छन्ति। यादृशी संगति भवति तादृशी ही बुद्धिः गुणाः दोषापि जायन्ते। आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अर्थात यादृशः व्यवहारः वयं न इच्छामः तादृशः व्यवहारः कदापि परेषां न समाचरेत्। यादृशः व्यवहारः वयं वाञ्छामः तादृशे परेषामपि कृते दातव्याः। साहसे श्रीः प्रतिवस्ति। अर्थात साहसे इति साहस उद्यमः, श्रीः इति लक्ष्मी प्रतिवस्ति, यानी यह मानवः उद्यमः करोति साहसं करोति तत्कृते लक्ष्मी अवश्यमेव प्राप्नोति वा। उद्यमेन सिद्ध्यन्ति कार्याणि न मनोरथे। यह कोऽपि कार्यं मानवः साधितुं वाञ्छति तत्कृते उद्यमम् आवश्यकं वर्तते। तिष्ठन् एव मानवः वाञ्छति मम कार्यं सिद्धं भवेत्, एतादृशः कदापि न भवति। उद्यमेन अवश्यमेव कर्तव्यः, तदेव कार्यं सिद्धं भवति इति कृत्वा उद्यमेन सिद्ध्यन्ति कार्याणि न मनोरथे। मनसि विचारणे कार्यं सिद्धं न भवति। सा विद्या या विमुक्ते। विद्या या महत्वपूर्ण सार्थकता मानवस्य मुक्ति ही भवेत्। सा विद्या सार्थकता इति कृत्वा सा विद्या या विमुक्तये। यत्र नार्यास्तु पूज्यन्ते रमन्ते तत्र देवता। अर्थात नारी ही सम्मानम अवश्यमेव भवेत्। यत्र नारी सम्मानम न भवति तत्र देवता अपि तत्र निवासम अपि न करोति इति अर्थे यत्र नार्यस्तु पूजन्ते रमन्ते तत्र देवता। अंतिम सूक्ति आलस्यम ही मनुष्याणाम शरीरस्थो महान रिपु। अर्थात मनुष्याणाम शरीरे महान रिपुवत् अस्माकं आलस्यः वर्तते। यदा वयम् आलस्यं कुर्मः तदा अस्माकं शरीरे द्वितीयः कोऽपि शत्रुमेव नास्ति। शत्रुवत् सः आलस्य अस्माभिः कृते
वैरं प्राप्नोति इति कृत्वा कदापि आलस्यं न करणीयाः। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। अतः छात्राः वयं सूक्तिपाठम् आदर्शवाचनं वा भावार्थसहितेन पठितम्। अधुना वयं किञ्चित् एक सूक्ति पठित्वा प्रश्नान् अपि कर्तव्याः। आलस्यं हि मनुष्याणां शरीरस्थो महान् रिपुः। अस्माकं शरीरे महान् रिपुवत् आलस्य वर्तते इति कृत्वा आलस्यं कदापि न कर्तव्यः। कीर्तिरस्य स जीवति सैव मानवः जीवति यस्मिन् पार्श्वे तस्य कीर्तिः अस्ति। हितं मनोहारी च दुर्लभम वचः। हितकारकम यानी बच्चों हमारे हितकारक भी हो और हमारे मन को भी अच्छा लगे, ऐसा वचन बहुत मुश्किल है बच्चों। यानी हमें अच्छा भी लगे और हमारा भला भी हो। तो जो हमारा भला करने वाला वाक्य होगा उसमें थोड़ी बहुत कटुता जरूर होगी। जैसे मैंने बताया ना कि हमारी पेट में कोई पीड़ा है तो उसको लेने वाली दवा खारी होती है बेटा। तो जो दवा खारी होती है उसको खाते ही पेट की जो पीड़ा है वो छूमंतर हो जाती है। छात्राणां कृते स्वाध्याय परमं तपः इति शास्त्रेषु उक्तम्। ऋषि मुनीनाम् अपि अयमेव वाक्यः यत् स्वाध्याय परमं तपः। विद्यार्थिनां कृते महान् तपः तत्कृते स्वाध्याय इति कृत्वा भवतां स्वाध्यायम् अवश्यमेव कर्तव्यः। अद्यत्वे ग्रीष्मावकाशस्य विश्रामः अपि अस्ति। तथा च कोरोना इति वायरस महामारी कृते विद्यालयस्य अवकाशं चिरात् जातम्। परञ्च छात्राः गृहे उपविश्यन् स्वाध्याय परमं तपः अस्य उक्तिः मनसि स्थिरीकृत्वा मन में ध्यान करके आप स्वाध्याय अवश्य करें। आपको जो पढ़ाया जा रहा है, आपको जो प्रतिदिन ई कंटेंट के द्वारा यानी आपको व्हाट्सएप वीडियो के द्वारा जो आपको ये काम दिया जा रहा है, इसको स्वाध्याय जरूर करें। आपको जो पढ़ाया जा रहा है इसको आप देखें, मनन करें। ये आपका सबसे बड़ा तप है। छात्राणां कृते मंदिरस्य चर्चस्य मस्जिदस्य गुरुद्वारे गन्तव्यं कोऽपि आवश्यकतामेव नास्ति। तत्कृते महान् तपः स्वाध्याय। अत्र प्रश्नः आगच्छति कार्याणि केन मन सिद्ध्यन्ति। कार्याणि केन सिद्ध्यति। कार्याणि केन सिद्ध्यन्ति। कार्य किससे सिद्ध होते हैं? तो बच्चों मैंने आपको सुनाया किससे काम सिद्ध होते हैं? उद्यमेन सिद्ध्यन्ति कार्याणि न मनोरथे। मेहनत करने से ही काम सिद्ध होते हैं। तो मैंने आपको ये बताया कार्याणि केन सिद्ध्यन्ति, कार्याणि उद्यमेन सिद्ध्यन्ति। तथा बच्चों केन इति प्रश्नवाचकः शब्दः। केन केन इति प्रश्नवाचकः शब्दः। अत्र किं स्थातव्यः? उद्यमेन। अत्र किं स्थातव्यः? उद्यमेन। कार्याणि उद्यमेन सिद्ध्यन्ति इति अस्य उत्तरम्। लक्ष्मी कुत्र निवसति? लक्ष्मी कुत्र निवसति? तदा अस्माभिः पूर्वं पठितम् आदर्शवाचने तथा च पाठे मया तस्य भावार्थमपि वर्णितम् अस्ति। पूर्वमेव भवतां कृते पाठितम् अस्ति। पाठितवान् वा? लक्ष्मी कुत्र निवसति?
लक्ष्मी साहसे उद्यमे। तो बच्चों उद्यम करोगे, मेहनत करोगे तो आपको लक्ष्मी की प्राप्ति होगी। लक्ष्मी को श्री भी कहते हैं। श्री का मतलब लक्ष्मी से कीर्ति आती है, लक्ष्मी से मान और बड़ाई प्राप्त होती है बच्चों। तो आपको साहस कैसे करना है, आपको मेहनत कैसे करनी है, आपको साहस और मेहनत करनी है। स्वाध्याय परमं तपः। इसीलिए मैंने आपके लिए ये वाक्य लिखा है, स्वाध्याय परमं तपः। दिखाइए इस वाक्य को, स्वाध्याय परमं तपः। यानी आपके लिए सबसे बड़ा महान तप स्वाध्याय है। आपके लिए सबसे बड़ा साहस जिसको बोलते हैं, साहस में सबसे बड़ी लक्ष्मी का निवास होता है। साहस से लक्ष्मी मिलती प्राप्त होती है। तो लक्ष्मी कुत्र निवसति, साहसे, लक्ष्मी साहसे निवसति। तो बच्चों समझ गए, सर्वे अवगच्छन्ति किं वा। अवगच्छन्ति का मतलब होता है हम समझते हैं। सर्वे अवगच्छन्ति तदा सर्वे अवगच्छन्ति इति अहम मन्ये। मनुष्याणां कीदृशम् आचरणं कर्तव्यं भवति। मनुष्याणां कीदृशम् आचरणं कर्तव्यं भवति। यानी मनुष्यों को कैसा आचरण करना चाहिए, मनुष्यों को कैसा आचरण करना चाहिए। तो बच्चों मैंने आपको बताया ना कि आत्मनः प्रतिकूलानि परेशान न समाचरे। जो हमें प्रतिकूल लगे, जो हमें प्रतिकूल लगे, हमें अच्छा नहीं लगे, वैसा हमें दूसरों के साथ में नहीं करना चाहिए। बच्चों ये महत्वपूर्ण वाक्य है हमारे लिए। सुक्तियां तो हमारे लिए महत्वपूर्ण है ही है, संपूर्ण सुक्तियां ही महत्वपूर्ण है। पारांश इयं सुक्ति आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अस्माकं पाठे लिखितम् अस्ति आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अस्य सूक्तस्य भावः अस्ति कि जो हमें प्रतिकूल लगता है वैसा आचरण हमें दूसरों के साथ नहीं करना चाहिए। तो दिखाएंगे कैमरामैन, आत्मनः प्रतिकूलानि परेशान न समाचरेत्। अपने को जो प्रतिकूल लगता है वो दूसरों के साथ व्यवहार ना करें। तो समझ गए बच्चों, हमें जो प्रतिकूल लगता है, हमें जो अच्छा नहीं लगता है, ऐसा व्यवहार दूसरों के साथ कभी मत करो। तदा अस्य प्रश्नस्य उत्तरं किं भविष्यति। मनुष्येण कीदृशम् आचरणं कर्तव्यम्। मनुष्येण कीदृशम् आचरणं कर्तव्यः या मनुष्येण कीदृशम् आचरणं कर्तव्यं भवति। आत्मनः प्रतिकूलानि परेषां न समाचरेत्। अस्य प्रश्नस्य उत्तरं भवति देवता कुत्र वसन्ति। देवता कुत्र वसन्ति। तो बच्चों मैंने आपको संस्कृत में भावार्थ भी समझाया, मुझे आशा है आप समझे होंगे। फिर भी मैं इस वाक्य का हिंदी में आपको अनुवाद करना चाहूंगा कि यत्र नार्यस्तु पूजन्ते रमन्ते तत्र देवता। हमारे यहाँ सूक्ति दी गई है कैमरामैन, यत्र नार्यस्तु पूजन्ते रमन्ते तत्र देवता। जहां पे नारी का सम्मान होता है, पूजा का मतलब ऐसा नहीं है कि वहां बिठा दिया जाए और आरती उतारी जाए, नहीं, सम्मान किया जाए, नारी को आदर दिया जाए। नारी का जहां सम्मान होता है, उसका आदर किया जाता है, उसको प्रतिष्ठा दी जाती है, वहां कहते हैं बच्चों देवता भी निवास करते हैं। तथा अस्य प्रश्नस्य उत्तरं किम। देवताः कुत्र वसन्ति। देवताः कुत्र वसन्ति।
देवता यत्र नार्यस्तु पूज्यन्ते तत्र वसन्ति। या हम बच्चों ये सुक्ति लिख सकते हैं, यत्र नार्यस्तु पूज्यन्ते रमन्ते तत्र देवता। जहां नारी की पूजा होती है वहां देवता निवास करते हैं। तदा छात्राः भवन्तः आशा से समीचिन्त्य पाठम् अवगच्छन्ति इति आशामहे। धन्यवादः, साधुवादः।